ओम गं गणपतये नमः, गणेश्वराय नमः, गणक्रीडाय नमः, गणनाथाय नमः, गणाधिपाय नमः, एकदंष्टाय नमः, वक्रतुण्डाय नमः, गजवक्त्राय नमः, महोदराय नमः, लंबोदराय नमः, धूम्रवर्णाय नमः, विकटाय नमः, विघ्ननायकाय नमः, सुमुखाय नमः, दुर्मुखाय नमः, बुद्धाय नमः, विघ्नराजाय नमः, भीमाय नमः, प्रमोदाय नमः, आनन्दाय नमः, सुरानन्दाय नमः, मदोत्कटाय नमः, हेरम्बाय नमः, शम्भराय नमः, शम्भवे नमः, लम्बकर्णाय नमः, महाबलाय नमः, नन्दनाय नमः, लम्बटाय नमः, भीमाय नमः, मेघनादाय नमः, गणञ्जयाय नमः, विनायकाय नमः, विरूपाक्षाय नमः, धीराय नमः, शूराय नमः, वरप्रदाय नमः, महागणपतये नमः, बुद्धिप्रदाय नमः, सिद्धिपतये नमः, सिद्ध्यै नमः, सिद्धिविनायकाय नमः, विघ्नोत्तमभयाय नमः, सिंहवाहनाय नमः, मोहनीप्रियाय नमः, कटिघण्टाय नमः, राजपुत्राय नमः, सकलाय नमः, सविताय नमः, अमिताय नमः, कूष्माण्डगणसम्भूताय नमः, दुर्जयाय नमः, दुर्जयाय नमः, भूपतये नमः, भुवनेशाय नमः, भूतानां प्रियाय नमः, अव्याय नमः, विश्वकर्त्रे नमः, विश्वमुखाय नमः, विश्वरूपाय नमः, निधये नमः, गुणये नमः, कवये नमः, कवीनां नृणां ब्रह्मण्यां नमः, ब्रह्मणस्पतये नमः, ज्येष्ठराजाय नमः, निधिपतये नमः, निधिप्रियपतिप्रियां हिरण्मय पुरस्तां सूर्यमण्डलमध्यगां कराह सिद्धहस्तां सिन्धुचरणां कोटदन्तपदे नमः, केलपुत्रे नमः, मुक्तां कुलपालकां किरीटिने नमः, कुण्डलने नमः, महारणे नमः, वनमालिने नमः, मनोमये नमः, वैमुख्यहतस्य श्रिये नमः, पादाहत्याधिपक्षते नमः, सद्योजातां नमः, स्वर्णभुजां नमः, मेघरणे नमः, दुर्नमितोतां नमः, दुष्स्वप्नहतां नमः, प्रहसनां नमः, गुरणे नमः, नादप्रतिष्ठितां नमः, स्वरूपां नमः, सर्वनेत्राधिवासां नमः, वेदास्त्राश्रयां नमः, पीताम्बरां नमः, खड्गधरां नमः, खड्गेन्दुकुलशेखरां नमः, चित्राङ्गस्यां दर्शनां नमः, पानचन्द्रां नमः, चतुर्भुजां नमः, योगाधिपां नमः, तारकस्तां नमः, पुरुषां नमः, गजकर्णां नमः, गणाधिराजां नमः, विजयस्थिरां नमः, गजपतने नमः, देवदेवां नमः, स्मरप्राणदीपकां नमः, वायुकीलां नमः, विपश्चितां नमः, वरदां नमः, नादपिण्डवराहकां नमः, वराहवदनां मृत्युञ्जयां व्याघ्राजीनां रामच्छाशक्तिरां नमः, देवत्राध्यां नमः, दैत्यमर्दनां नमः, शम्भवक्त्रोद्भवां नमः, शम्भुकोपज्ञां नमः, शम्भुहासुभवें नमः, शम्भुतेजसे नमः, शिवाशोकहारणे नमः, पार्वती सुखावहां नमः, गौरीनन्दनां श्रेणिकेतनां नमः, पार्वती शङ्करोत्सङ्ग खिरणोत्सवराणां नमः, समस्त जगदाधारां नमः, वरकुञ्जराजनिबन्धनां नमः, वरनटुभुजां नमः, हृष्टसुतां नमः, प्रसन्नात्मने नमः। सर्वदिव्यमङ्गलविग्रहाय गुरुवाराय विजयगणपति स्वामिने नमः। नानाविध परिमलपत्रपुष्पाक्षतय पूजयामि। तां मृगतं विगतं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सर्वं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां सुधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीमचतिं दीप्तां वसदां वसदारण्यं नमामि कमलां कान्तां क्षमां क्रोधसम्पूर्णग्रहप्रदां बुद्धिमनगामहे वल्लभामशोकामृतां दीप्तां लोकशोकविनाशिनीं धर्मयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्मप्रियं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रासादामुखीं प्रभां चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्द्रां इन्दुशीतलां आह्लादजननीं तुष्टिं शिवां शिवकरीं गतिं विमलां विश्वनीं पुष्टिं दारदनादिनीं प्रीतपुष्करणीं शान्तां शुक्रमाल्यां पराश्रयां भास्करीं दुर्व्यां वरारोहां यशस्विनीं वसुन्धरामदाराङ्गां हरिणीं हेममालिनीं दलदारकरीं बुद्धिं त्रेण सौम्यां शिवप्रदां द्रव्येष्पदानन्दां लक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां यां मङ्गलादेवीं विष्णुवक्षस्थलस्थां विष्णुवतीं प्रसन्नाक्षीं नारायण समास्तां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रवाणीं लोकां महाकालीं ब्रह्म विष्णु त्रिकालज्ञान सम्पन्नां नमामि भुवनेश्वरीं श्री आद्यादि श्री महालक्ष्मी देव्यै नमः। नानाविध परिमलपत्रपुष्पाणि समर्पयामि। सद्योजातादि पञ्च पञ्चहारतिं सद्योजातं प्रपद्यामि। सद्योजाताय वै नमो नमः। भवे भवे नाथ भवे मम स्वमां भवोद्भवाय नमः। वामदेवाय नमो। घोरेभ्यो घोरेभ्यो ॐ अग्निर्नः पातु कृत्तिका नक्षत्रं देवमिन्द्रियम्। इदमागां विचर्यम् यस्य।